रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकरालम् रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तभेतालभेद्यं रं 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 राक्षसान्तं सकलदिशयशं नमामि खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपम् खं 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 खड्गरूपं त्रिभुवननिलयं देवतासुप्रकाशम् खं खं खं, खं कल्पवृक्षं मणिमयमकुटं मायमायास्वरूपम् खं खं खं, खं कालचक्रं सकलदिशयशम् नमामि इम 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इम इम इं सिद्धयोगं नतजनसदयम् आर्यपूजार्चिताङ्गम् इम इम इं सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इम इम इं चित्स्वरूपं सकलदिशयशं रामदूतन्नमामि साक्षिरूपम् विकसितवदनं पिङ्गलाक्षं सुरक्षं शं सं सत्यगीतं सकलमुनिस्तुतं शास्त्रसम्पत्करीयम् मवेदं निपुणसुललितं नित्यतत्त्वं स्वरूपं शं शं शावधानं सकलदिशयशम् रामदूतन्नमामि हम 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 सरूप स्फुट विकट मुख सूक्ष्म सूक्ष्म हम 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 अंतरात्म रविशि नयन रम्य हम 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम् हम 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 हं सहं सं सकलदिशयशं रामदूतन्नमामि इति श्रीरामदूताञ्जनेयस्तोत्रं सम्पूर्णम्